संबंधे भाषा का पूजा करना शिखावंदन प्रयोग है भीष्म इत्यादि अस्ति सर्वेभ्यः संस्कृतभारतीयेभ्यः आदौ प्रणामान् समर्प्य विशिष्य सभायां बहवः ज्येष्ठाः मम विषय विशिष्य मम येषु श्रद्धातिशयः वर्तते तादृशाः ज्येष्ठाः अपि समागताः सन्ति डाक्टर् शङ्करावधानः आगताः सन्ति तथैव संस्कृतभारत्या लक्ष्मीनारायणमहोदयः आगतवान् एवं बहवः ज्येष्ठाः आगताः सन्ति तान् सर्वानपि वचनकुसुमैः प्रतोष्य न्यायसमहितविषये यथापि अथवा यथासमयं समयशब्दस्य शास्त्ररीत्यर्थोऽपि अस्ति कालरीत्यर्थोऽपि अस्ति तस्मात् यथासमयं यथा ज्ञानं च तत्र भवतां प्रस्तावत् उपन्यस्तुम् अहं बोधमनुभवामि विशिष्य गीर्वाणवैभव इति व्याख्यानमालिकायाः नाम वर्तते वैभव विभवस् विभवः इत्यस्य सम्पदित्यर्थः विशिष्य गीर्वाणभाषायाः भाषायां विद्यमानासु सम्पत्सु न्यायावापि विशिष्य अधितमां राजन्ते अन्यदपि वक्तुं शक्यते यत् एतद्विषये विदुषा मतमिदं वर्तते यत् मैग्जीन्स् इति आङ्ग्लभाषायां यत् कथ्यते कन्नडभाषायां वा कार्यक्रमम् इति कथ्यते ते वस्तुतः न्यायार्थे एते शब्दाः पर्यायरूपेण प्रयुज्यन्ते परन्तु एतेपि सर्वात्मन साम्यं न भजन्ते इति विदुषाम् अभिप्रायः तस्मात् न्यायः इति यद्वर्तते एषः संस्कृतस्यैव विशिष्टः विभवः अन्यत्र नास्ति इत्यतः गीर्वाणवैभवम् इत्यत्र न्यायप्रसङ्गः विशेषेण युज्यते इति मामकेन तत्र न्यायप्रसङ्गः वस्तुतः न्यायार्थम् एक एव ग्रन्थः इति प्राचीनः कोऽपि नोपलभ्यते न्यायकुसुमाङ्गनी इत्यादयः ग्रन्थाः सन्ति एव न्यायशास्त्रम् अन्यत् अत्र मया प्रस्तोष्यमाणाः न्यायाः अन्ये विद्यन्ते एते विशिष्य शास्त्रेषु तत्र तत्र प्रसङ्गवशात् केचन न्यायाः सुबोधार्थं तत्र तत्र उपदिश्यन्ते केचन हितोपदेशपञ्चतन्त्रादिषु काव्ये सति दृष्टान्तरूपेण वा सुखबोधार्थं वा तत्र तत्र उपदिश्यन्ते तादृशान् न्यायान् सङ्कलय्य विशिष्य ये अभियुक्ताः विद्यन्ते अथवा ये वा शब्दप्रयोगमर्मज्ञाः यद्वा अथवा उपन्यासचणाः ये वर्तन्ते ते उपन्यासकचणाः ये वर्तन्ते ते मध्ये मध्ये एतादृशान् न्यायान् योजयन्ति तेन तेषां वचनमपि अथवा व्याख्यानमपि अत्यन्तम् आकर्षकं भवति प्रसङ्गे सम्भाषणावसरे प्रसङ्गवशात् मध्ये मध्ये एतेषां न्यायानां संयोजनं विदुषां वचनेषु व्याख्यानेषु वयं द्रष्टुं शक्नुमः अत्र यथा मया प्रागुक्तं शास्त्रेषु उपयुक्ताः केचन न्यायाः अस्माभिः लोके स्वीकृतास्सन्ति तथैव पञ्चतन्त्रादिषु काव्येषु अपि उपयुक्ताः प्रयुक्ताः न्यायाः स्वीकृतास्सन्ति उदाहरणार्थमेकं वदामि पातञ्जलमहाभाष्ये व्याकरणमहाभाष्ये शब्दप्रयोगविषये आदौ पतञ्जलिः प्रस्तौति तत्र शब्दाः प्रयोक्तव्याः न वा इति केषाञ्चित् जिज्ञासा ते वदन्ति न वयं शब्दप्रयोगं कुर्मः चेत् सम्भाषणं कुर्मः चेत् दोषाः सम्भवन्ति दोषेण तु दोषास्तु महते अनर्थाय कल्पन्ते तस्मात् वयं प्रयोगव्यवहारमेव न कुर्मः वा व्यवहारमेव न कुर्मः इति केचित् तव एतं वाक्यं प्रत्याख्यातुं पतञ्जलिः किञ्चन वाक्यं वदति न हि भिक्षुतास्सन्ति इति न हि मृगास्सन्ति इति यवावोप्यन्ते न हि भिक्षुतास्सन्ति इति स्थालो नाधिश्रीयन्ते न हि मृगास्सन्ति इति यवावोप्यन्ते यवानाम् आवाहः यः कृषकः करोति सः अहमिदानीम् आवाहमिदावापं करोमि चेत् एतत् वदति तदनन्तरं मृगाः आपत्य नाशं कुर्वन्ति तस्मात् अहं कृषिकर्म एव न करोमि इति कृषकः कदापि न चिन्तयति न हि भिक्षुकाः सन्ति इति स्थाल्याः नाधिश्रीयन्ते अहं पचामि चेत् स्थाल्यः नाम एतत् पाकपात्रम् अहं पचामि चेत् अधिश्रयणं नाम पाकपात्रस्य निधानं तत्र चुल्यां निधानम्
अहम पचा चेत स्थाली स्थाली अतिशयन नाम पाककार्यम अहम पचा चेत अन भिक्षुका आगमिष्य तेजेयन तस्मा पाकमे न क्या लोके संभाषण अथवा वाक् प्रयोग कूम चेत दोषा होती तस्मा शब्द प्रयोग न कौमी कथन अनुचित प्रसंग अयं प्रसंग अस्मास्वी बहु युज्य केशांचित भीति अहम ड्रैविंग कौमी चेत एक्सीडेंट इत्यादिकं संभव मम महती भीति अस्त दैवज्ञेन उक्तमस्ति साढ़ेसात्र वर्तते ड्रैविंग मा करोति इति युक्तिमत्र अन्यां युक्तिमपि योजयति तस्मात् अहं ड्रैविंग एव न करोमि इति वदति चेत् कश्चित् एतत् स्वीकारार्हं नास्ति यत् अस्मिन् काले परिवर्तनकाले अस्माभिः यद्यत् सौकर्यार्थं यद्यत् अध्येतव्यं तत्र अग्रे समस्याः सम्भविष्यन्ति चेत् समस्यानाम् अग्रे परिहारोपायः अस्माभिः चिन्तनीयः न तु प्रवृत्तिरेव न करणीया इति तु प्रवृत्तेरेव अकरणं न युज्यते इति अस्य न्यायस्य तात्पर्यम् एवम् अयं न्यायः लोकेऽपि उपयुक्तः शास्त्रे आदौ प्रयुक्तः कस्मिंश्चित् प्रकरणे न्यायान्तरं पञ्चतन्त्रे अथवा अन्यं न्यायं काव्येषु अलङ्कारेषु वर्तते अन्यः कश्चन न्यायः कैमुतिकन्यायः अलङ्कारशास्त्रे प्रयुज्यते कैमुत्येन अर्थसंसिद्धिः काव्यार्थापत्तिरुच्यते काव्यार्थापत्तिरुच्यते इति कथयति कैमुतिकन्याये कस्यचित् विवक्षितस्य अर्थस्य स्वयमेव सिद्धिर्भवति चेत् काव्यार्थापत्त्यलङ्कारः किमुत इत्यस्य सम्बद्धं कैमुत्यं कैमुतिकम् इति रूपद्वयमपि सिद्ध्यति उदाहरणं वदामि चेत् स्पष्टं भवति सजितस्त्वन्मुखेनेन्दुः कावार्ता सरसीरुहाम् इति उदाहरणम् सह इंदु त्वन्मुखेन जितः तव मुखस्य कांतिः तावती वर्तते तव मुखस्य आह्लादकत्वं तावत् वर्तते तेन सह चंद्रः एव पराजितः अस्ति परास्तः अस्ति कावार्ता सरसीरुहाम् पुनः सरसीरुहाणि कमलानि अपि परास्तानि तिरोहितानि भवन्ति इति पुनः कावार्ता तत्र कतेश तासां कावार्ता तन्नाम तानि परास्तानि तिरोहितानि भवन्ति इति अर्थतः सिद्ध्यति इत्यभिप्रायः वस्तुतः कमलेभ्योऽपि आह्लादकत्वम् अधिकं वर्तते चन्द्रे सः चन्द्रः एव अस्याः मुखस्य आह्लादकत्वेन तिरोहितः वर्तते परास्तः वर्तते तर्हि एतत् पुनः वक्तव्यमिति नास्ति कमलानि तिरोहितानि अथवा परास्तानि भवन्ति इति वक्तव्यं नास्ति अर्थतः सिद्ध्यति इत्यर्थः का वार्ता सरसि एव तत्र कैमुतिकन्यायः प्रयुक्तः अस्तु किञ्चित् संस्कृतस्य परित्यागः मास्तु इति एकमस्ति किञ्चित् अहं यथा अचः आगच्छति तथा इति यथा कर्णं प्रत्येव आगच्छति कर्णाभ्याम् ऊर्ध्वं यथा न गच्छेत् तथा यदिश तत्र तथा अस्ति कैमुतिकन्यायः इति अस्माभिः प्रयुज्यते लोकेऽपि एतादृशन्यायानां प्रयोगः अस्ति उदाहरणार्थं माननीयाः संस्कृत कर्णाटकसंस्कृतविश्वविद्यालयस्य कुलपतयः उपागतः अस्ति तेभ्यः संस्कृतभारतीपक्षतः स्वागतं व्याहृत्य मम उपन्यासं वर्तयिष्ये वैयक्तिकान् प्रणामान् स्वागतं च व्याहृत्य अहं मदीयं वाग्व्यापारं वर्तयिष्ये कैमुतिकन्यायस्य लोके बहु रूढिर्वयोगः अस्ति वयं वदामः कदाचित् आस्ट्रेलिया टूर् अस्ति भारतस्य तत्र विराट् कोह्ली एव बौन्सर्स् फेस् कर्तुं शक्नोति वा न वा टैलेण्डर् विषये काकिं वा वक्तव्यं किमुत टैलेण्डर्स् इति वदामः तेन अर्थतः सिद्ध्यति यत् ते टैलेण्डर्स् फेस् कर्तुं न शक्नुवन्ति इति अर्थतः सिद्ध्यति लोके बहुधा अस्माकं व्यवहारः एवं शास्त्रेषु तत्र तत्र प्रयुक्ताः ये न्यायाः सन्ति काव्येषु अपि तत्र तत्र प्रयुक्ताः ये न्यायाः सन्ति ते लोकेऽपि अस्माकम् उपयुक्ताः इत्यतः विद्वांसः तत्र तत्र प्रसङ्गेषु एतान् न्यायान् प्रयुञ्जते इति किञ्चित् उपघातरूपेण उक्त्वा इदानीं तादृशाः बहवः न्यायाः सन्ति
विंशदाधिक पंचाशदधिक पंचशताधिक न्यायाः संगृहीताः सन्ति तत्र मुख्य रस्यांश्च न्यायान् संगृह्य प्रस्तोतुम् इच्छामि आदौ विषक्रमे न्यायः चातुश्लोकेषु अपि अयं श्लोकः प्रसिद्धः वर्तते कश्चित् आगत्य पृच्छति विप्रास्मिन् नगरे महान् कथयगः तालकुर्माणां गणः प्रश्नोत्तररूपेण अस्ति अयं श्लोकः कश्चित् आगत्य पृच्छति हे विप्र अस्मिन् नगरे कः महान् तत् कथय अस्मिन् नगरे महान् जनः को वर्तते इति पृच्छति तदानीं सः विप्रः उत्तरयति तालद्रुमाणां गणः अस्माकं नगरे महान् वर्तते तालवृक्षाणां समूहः वस्तुतः प्रष्टुः अभिप्रायः अस्ति महान् जनः कः इति अभिप्रायः परन्तु सः वदति अस्माकं नगरे तालद्रुमाणां गणः महान् महान्तः जनाः न सन्ति इति अभिप्रायेण सः तथा कृते पुनः प्रायः मम प्रश्नस्य आशयः अनेन नावगतः स्यात् इति धिया सः पुनः प्रश्नान्तरं करोति शक्तः कः अस्तु भवता नावगतं शक्तः अस्मिन् नगरे शक्तः शक्तिमान् मनुष्यः कः वर्तते इति पृच्छति चेत् परवित्तदारहणे सर्वोऽपि शक्तो जनः परेषां वित्तस्य दाराणां च हरणे सर्वोऽपि शक्तः अत्र अशक्तः इति कोऽपि नास्ति सर्वेऽपि शक्तः तन्नाम अत्यन्तम् अयम् एतत् नगरमेव दुष्टं नगरम् इति अभिप्रायेण सिद्धम् पुनः पृच्छति को दाता अस्तु शक्तः कोऽपि नास्ति तर्हि दाता वा कोऽपि अस्ति वा इति चेत् अस्ति कः रजकोदरादि वसनं प्रातर्गृहीत्वा दिशि रजकः अस्ति महान् दाता प्रातः स्वीकरोति अविलम्बेन रात्रावेव प्रत्यर्पयति एतत् श्रुत्वा सः महता खेदेन वदति कस्मात् जीवसि हे सखि वस्तुतः दुष्टेषु नगरेषु सज्जनेन वासः न करणीयः एतादृशेषु नगरेषु तर्हि कस्मात् कारणात् त्वं जीवसि इति पृच्छति चेत् विषकृमिन्यायेन जीवाम्यहं विषकृमिन्यायेन अहमत्र जीवामि विषकृमिन्यायः इति कश्चित् अस्ति वस्तुतः विषम् अस्माकम् असह्यं वयं तत्र विषं स्वीकर्तुमः विषमयप्रदेशे वयं स्थातुं न शक्नुमः परन्तु विशेषु एव क्रिमयः उत्पद्यन्ते जीवन्ति एकस्य मनुष्यस्य असह्यं यद्वर्तते तत् अपरस्य कस्यचित् तत् भिन्नमनस्कस्य असह्यं भवति एकस्य अपथ्यं यद्भवति तत् अन्यस्य भिन्नमनस्कस्य कस्यचित् सह्यं भवति अथवा पथ्यं अतः आङ्ग्लभाषायाम् अस्ति वन् मेन्स् फुड् इस् अनदर् मेन्स् पाय्सन् इति कथ्यते आङ्ग्लभाषायाम् अस्मिन् अर्थे वर्तते तत् सादृश्यं वर्तते एतस्य न्यायस्य विषयकृमिन्यायः इति कथ्यते कदाचित् राजकीयजनाः भवन्ति ते राज्ये समस्यामेव इच्छन्ति यावत्पर्यन्तं समस्या भवति तावत्पर्यन्तं तेषां समस्या यावत्पर्यन्तं भवति तावत्पर्यन्तं तेषाम् अधिकारः भवति अतः ते समस्यां परिहर्तुं नेच्छन्ति तादृशाः तादृशानां कृते विषयकृमिन्यायः सुष्ठु युज्यते इति न्यायस्य अभिप्रायः अवगतः यदि नावगतं तर्हि तत्रैव भवन्तः प्रष्टुं शक्नुवन्ति नो चेत् अग्रे अश्वतरीकर्तन्यायः इति न्यायः अश्वतरी इति कश्चन जन्तुविशेषः खरस्य गर्दभस्य अश्वस्त्रियाम् उत्पन्नः गर्दभेन अश्वस्त्रियाम् उत्पन्नः कश्चन जन्तुः अश्वतरी इति कथ्यते तस्याः अश्वतर्याः कश्चन विशेषः सः यदा सा अश्वतरी यदा प्रसूते तदानीं पुत्रम् उत्पादयति तदानीम् अश्वतरी मरिष्यति इति विषयः तस्मात् यत्र कश्चित् अपरं प्रीत्या पोषयति वा प्रवर्धयति वा सः यदि यः पोषितः आत्मना पोषितः प्रीत्या सः यदि आत्मानमेव घातयति तस्मिन्नर्थे अश्वतरीगर्भन्यायः इति लोके प्रयुज्यते पञ्चतन्त्रे कश्चन श्लोकः वर्तते सकृद्दुष्टमपीष्टं यः पुनः सन्धातुमिच्छति स मृत्युमुपगृह्णाति गर्भमश्वतरी यथा इति पञ्चतन्त्रे प्रयुक्तः श्लोकः सकृत् दुष्टम् अपि कश्चन इष्टः मनुष्यः परन्तु सः सकृत् दुष्टः दौष्ट्यमाचरितं तेन दुष्टाः दूरतस्थाप्य ते अस्माभिः पुनः न सन्धातव्याः यः कश्चित्
अयम इष्टः वर्तते अयम मम जनः अस्ति आत्मीयः अस्ति एकवारं दोष्टम् आचरितं भवतु इतः परं सः तथा न करिष्यति इति विश्वासेन पुनरपि यदि कश्चित् सन्धातुमिच्छति तर्हि सः मृत्युम् उपगृह्णाति तस्य दृष्टान्तरूपेण गर्भम् अश्वतरी यथा अश्वतरी गर्भं प्राप्य मृत्युम् उपगच्छति गर्भः अश्वतर्याः इष्टः भवति सर्वेषां कृते खलु गर्भः इष्टः अपत्यप्राप्तिः सर्वेषाम् इष्टमेव तथा प्रेम्णा धृतः गर्भः प्रेम्णा बहिरानीतः गर्भः यदा आत्मानमेव विभाति तस्मिन्नर्थे अश्वतरीगर्भन्यायः इति प्रयुज्यते तस्मिन्नेव अर्थे वृश्चिकीगर्भन्यायः कर्कटकीगर्भन्यायः इत्यपि कथ्यन्ते अभिप्रायः समानः वृश्चिकेष्वपि अयम् इयमेव स्थितिः कर्कटकीष्वपि अयमेव स्थितिः कदल्यास्तु प्रसिद्धं कदली यदा तलवती भवति तदानीं तलस्य उत्पत्तौ सत्यं कदली नश्यति इति प्रसिद्धं तस्मात् कदली न्यायः इत्यपि प्रयुज्यते अर्थस्तु समानः एवं यदा कदाचित् कश्चित् आत्मना पोषितः आत्मानमेव विघाति तदानीम् अश्वतरीगर्भन्यायः इति वक्तुं शक्यते अन्ते पृच्छतु अहमेव वदिष्यामि अपरः न्यायः वर्तते गोपगृहिणी न्यायः इति कश्चित् अस्ति अयं न्यायः अवगन्तव्यश्चेत् काचित् कथा अपेक्षिता काचित् कथयति हत्वानृपं प्रतिमवाप्य भुजङ्गदष्टं तस्मिन् श्लोके तस्याः कथा वर्तते व्यथा वर्तते काचित् सा अन्यसक्ता वस्तुतः राजपत्नी अन्यसक्ता आसीत् अन्यं प्राप्तुं स्वपतिं राजानं विषप्राशनेन मारयति हत्वानृपं तदनन्तरम् अन्यः यः वर्तते तेन सह पलायत येन सह पलायत सः भुजङ्गेन दष्टस्य मृतः हत्वानृपं पतिमवाप्य भुजङ्गदष्टं पतिमवाप्य भुजङ्गदष्टं भुजेन भुजङ्गदंशनेन मारितः पतिः तदनन्तरं जीविकार्थं किं करणीयमिति मार्गान्तरम् अप्राप्य सा देशान्तरे विधिवशात् गणिकास्मिजाता गणिका नाम वेश्या देशान्तरं प्राप्य जीवनार्थं वेश्यावृत्तिं सा आरब्धवती सा वेश्यात्वेन यदा आसीत् तदानीं कश्चन पुरुषः तया सह सङ्गमं कर्तुम् आगतः तदनन्तरं ज्ञातुं यत् पति राजा यः पतिः आसीत् तेन सह यदा एषः आसीत् तदानीं कश्चन पुत्रः यः उत्पन्नः सः एव इदानीम् आगतः समागमार्थम् अत्यन्तम् आकुला भवति सः यः समागमार्थम् आगतः सोऽपि आकुलितः भवति एषापि आकुलिता भवति उभावपि इतः परं जीवनं न कार्यम् इति पापप्रत्यया उभावपि चिताम् आरोहतः एतत् आत्महत्यार्थं चिताम् आरोहतः तत्रापि सः पुत्रः चितायां दग्धः भवति एषा यदा अर्थं दग्धा भवति तदानीं पुनः जीविताशा तां ततः बहिरानयति सा पूर्णतया तत्र स्थातुं न शक्नोति वेदनया सा भीत ततः पलायति तदनन्तरं पुत्रं स्वकं समधिगम्य चितां प्रविष्टा तदनन्तरं यदा सा गच्छति स्म तदानीम् अर्थं दग्धा सा यदा गच्छति स्म तदानीं कश्चन गोपालकः तां दृष्ट्वा आगच्छतु अहं त्वां पालयिष्यामि इति सः नयति तेन सह जीवनावसरे एषापि तक्रविक्रयणेन एतस्याः जीवन
क्रमः आसीत् तक्र विक्रयणं कुर्वति सः जीवनं यापयन्ति आसीत् तदानीं यत् तस्य दिवसस्य जीवनार्थं तस्य दिवसस्य किञ्चित् प्राप्तुं यावत् तक्रम् आसीत् तत् तक्रमपि पतितं कुत्रचित् तक्र भाण्डं पतितं तदानीं सः वदति तदानीं सः पूर्वतनं सर्वं चिन्तयित्वा तत्र शोचति शोचामि गोपदेवी कथमद्य तक्रम् वस्तुतः तावत्याम् उत्तमस्थितौ अहम् आसम् तदनन्तरं क्रमेण यत्र यत्र गताहं तत्र सर्वत्रापि विपदः एव समागताः इदानीं तक्रार्थमपि शोचनस्थितिः मम समुपागता इति सा शोचति इति तस्याः स्थितिः यस्य मनुष्यस्य यत्र यत्र गच्छति तत्र तत्र विपदः एव भवति केषाञ्चित् भवति एकं बिस्नेस् आरभते तत् लास् भवति अन्यत्र गच्छति तत्र पुनः अन्या समस्या काचित् पुनः अन्यं मार्गम् आश्रयति एवं क्रमेण अधोधः गमनमेव यस्य भवति तस्य गोपगृहिणीनां न्यायः युज्यते केचन न्यायाः तादृशाः भवन्ति किञ्चित् पूर्वकथायुक्ताः भवन्ति केचित् शब्देनैव अवगन्तुं शक्यन्ते अपरः वधूहस्तमाशमापनन्यायः कस्यचित् गृहे कश्चन सम्प्रदायः आसीत् मध्याह्ने भिक्षाकाले भिक्षुकाः ये आगच्छन्ति तेभ्यः एकमुष्टिपरिमिता माशस्य प्रदानं प्रतिदिनं सम्प्रदायः कस्यचित् गृहे एकमुष्टिपरिमितमाशस्य प्रदानं बहवः जनाः आसन् प्रतिदिनम् आगन्ताः भिक्षुकाः बहवः भवन्ति स्म अर्थिनः बहवः भवन्ति स्म प्रतिदिनं माशाः अपि अधिकाः नष्टाः भवन्ति स्म सः चिन्तयति मम पुत्रस्य विवाहः जातः वधूः या स्नुषा आगता अस्ति सा अष्टवर्षदेशीया वर्तते गृहे सम्प्रदायतः एकमुष्टिपरिमिताः माशाः देयाः इति मम मुष्टिः महती अस्ति स्नुषायाः मुष्टिः लघ्वी वर्तते अतः तस्याः मुष्ट्या यदि अहं मापनं करिष्यामि तर्हि माषाः रक्षिताः भविष्यन्ति इति धिया सः वध्वा माषमापनं कृत्वा सः तत् कारयति स्म दिनद्वयं जातं वस्तुतः दिनद्वये माषाः रक्षिताः अभवन् तृतीयदिने तदनन्तरं च यात्रा ये अर्थिनः दशगुणिताः जाताः किमर्थं पूर्वं तु एषः वृद्धः ददाति स्म इदानीं तु वधूः सुन्दरी ददाति तां द्रष्टुकामेव बहुसङ्ख्याकाः आगन्तुम् आगताः माषाः द्विगुणिताः व्ययीभूताः इति न्यायस्य पृष्ठवर्तिनी वधू हस्तमाषमापनन्यायः कदाचित् वयं शार्ट्कट् मार्गम् आशयामः किञ्चित् किमपि रक्षितं भवतु तथा वयं किमपि मार्गान्तरम् आश्रित्य तदानीं व्ययः यत्र यदा अधिकः भवति तत्र अयं न्यायः स्वीकर्तुं शक्यते कदाचित् तथा भवति अयं मार्गः सरलः अस्ति वन् वे अस्ति तथापि कोऽपि नास्ति शीघ्रं गृहं प्राप्तुं शक्नोमि इति सः मार्गः आश्रयति तत्रैव पुरस्तात् तिष्ठति धियः धनं नष्टं भवति तादृशप्रसङ्गे वधूहस्तमाशमापनन्यायः युज्यते अपरः घट्टकुटीप्रधानन्यायः इत्यस्ति सः अपि तस्मिन्नेव अर्थे प्रायेण वर्तते घट्टकुटी इत्यस्य टोल् गेट् इत्यर्थः कन्नडे सुङ्गतघट्ट इति कथ्यते घट्टकुटी कश्चित् मार्गेण गच्छति तत्र नगरान्तरं प्रवेष्टव्यं चेत् तत्र किञ्चित् धनं देयं सः चिन्तयति यत्र तादृशः तत्र धनस्वीकर्तारः यत्र तिष्ठन्ति तत्र अहं गच्छामि चेत् देयं भवति सः वणिक् वर्तते सः गच्छति स्म रात्रिः जातः आसीत् किञ्चित् अपरः मार्गः वर्तते तेन मार्गेण गच्छामि चेत् किञ्चित् अनन्तरम् अयो मार्गः लभ्यते अतः गच्छामि चेत् यत् अत्र यत् दातव्यं धनं तत् रक्षितं भवति इति सः किञ्चित् मार्गान्तरं स्वीकृतवान् रात्रिरासीत् सः अरण्यमार्गः सः गतः तत्र मार्गभ्रष्टः जातः आरात्रि सञ्चरणं कृत्वा प्रातः पुनः मुख्यमार्गं प्राप्तः सः मार्गः कः टोल् गेट् कृतः तत्र धनं दत्वा पुनः अग्रे गन्तव्यम् आपतितम्
रात्रो संचार पूर्ण रात्रि तथा यदा वयम् अत्यधिकां बुद्धिम् उपयुञ्ज्महे प्रदर्शयामः तत्र वयम् अत्यधिकं श्रमं अनुभवामः तत्र अयं न्यायः उपयोक्तुं शक्यः। अनन्तरं वैयर्थ्यबोधकन्यायः प्रसिद्धाः बहवः न्यायाः सन्ति एतत् कर्म व्यर्थं निरर्थकं प्रयोजनं नास्ति इति कथयितुं अस्मिन् अर्थे बहवः न्यायाः उपलभ्यन्ते अतः एकत्रैव रीत्या स्थापितवान् अस्मि। पिष्टवेषणन्यायः पिष्टं ग्रैंडेड वस्तु यद् भवति तस्य पुनः पेषणं प्रयोजनं नास्ति एतत् अन्यस्मिन् अर्थे प्रयुज्यते यदा उपन्यासकः उक्तमेव पुनः पुनः उक्त्वा बोरिङ्ग् करोति अध्यापकः तदानीमपि एषः किं पिष्टपेषणं करोति इति कथयति इति पिष्टपेषणं ज्ञायते। अपरं वर्तते काकदन्तपरीक्षान्यायः काकानां कति दन्ताः ज्ञात्वा किं प्रयोजनं किमपि ज्ञातं सामान्यतः रिसर्च् फील्ड् यत् वर्तते तत्र सर्वेपि आदौ पृच्छन्ति प्रयोजनं किम् इति पृच्छन्ति यदा यत्किमपि अस्माभिः रिसर्च् वा संशोधनं वा यत्किमपि कर्तव्यं तत्र किमपि प्रयोजनं स्यात् यदि प्रयोजनं नास्ति तर्हि तादृशविषये परिश्रमं कुर्मः चेत् तद् व्यर्थमेव भवति तस्मात् काकस्य कति दन्तास्सन्ति इति ज्ञात्वा किं प्रयोजनं किमपि नास्ति केवलमेकं गूगल् मध्ये स्थापयतु उपयुक्तं इदानीन्तनकाले सर्वमपि विज्ञानत्वेन स्वीक्रियते ज्ञातव्यमिति इत्यर्थे अस्ति परन्तु प्रयोजनम् अपेक्षितं प्रयोजनं यत्र न भवति तादृशकर्माणि नाचरणीयानि इत्यर्थे अयं ज्ञानः प्रयुक्तः काकदन्तपरीक्षादिना तस्मिन् अर्थे कश्चन श्लोकः वर्तते काकस्य कति वा दन्तः मेषस्य अण्डं कियत्परं मेषस्य अण्डस्य एतत् वेट् किमस्ति इति कश्चित् एतत् करोति चेत् उत्तरार्थं मया न स्मर्यते तस्मात् तावदेव स्थापितवान् अस्मि कदाचित् पूर्वं श्रुतः श्लोकः अरण्यरोदनन्यायः इति अरण्यरोदनं क्रियते चेत् श्रोता कोऽपि न भवति तेन प्रयोजनं किमपि न सिद्ध्यति साहाय्यं किमपि न सिद्ध्यति अरण्यरोदनं कुर्मः चेत् साहाय्यं न सिद्ध्यति तेन प्रयोजनमपि नास्ति तस्मात् अरण्यरोदनन्यायः आकाशमुष्टिहनन्यायः आकाशं मुष्ट्या हन्ति चेत् मुष्टिः किमपि प्रयोजनं नास्ति कमपि जनं कश्चित् यदि हन्यात् तर्हि किमपि प्रयोजनं भवति आकाशस्य हनन्य प्रयोजनं समुद्रमुष्टिन्या समुद्रे वृष्टिर्भवति चेत् प्रयोजनं नास्ति धनिकाः एव पुनः पुनः अत्यधिकं धनं प्राप्नुवन्ति चेत् प्रयोजनं नास्ति इत्यर्थे समुद्रवृष्टिन्यायः इति प्रयुक्तः ऊषरवृष्टिन्यायः इति ऊषरं नाम मरुभूमिः तत्र वृष्टिर्भवति चेत् प्रयोजनं नास्ति जलं न तिष्ठति तत्र अन्तर्जलस्य तु प्रयोजनं न भवति तस्मिन् अर्थे ऊषरवृष्टिन्यायः इति तुषखण्डनन्यायः तुषस्य खण्डनं यत् व्रीहीण खण्डनेन तण्डुलाः लभ्यन्ते कुट्टूल् इति उच्यते व्रीहीणां खण्डनेन तण्डुलाः लभ्यन्ते तुषाः नाम हुट्टु इति उच्यते तस्य खण्डनेन किमपि प्रयोजनं नास्ति व्यर्थमेव भवति इति तुषखण्डनन्यायः तस्मिन् अर्थे हितोपदेशे कश्चन श्लोकः अस्ति अविचारयतो युक्तिकथनं तुषखण्डनं यस्य विचारः एव नास्ति नाम स्वबुद्धिर्नास्ति तस्य युक्तिकथनं एतत् युक्तम् एतत् अयुक्तम् इत्यादिकं कथनम् इत्यादिकस्य कथनं तुषखण्डनं भवति प्रयोजनं नास्ति तस्य तु किमपि प्रयोजनं नास्ति यस्य नास्ति स्वयं प्रज्ञा शास्त्रं तस्य करोति किमिति श्लोकात्रमपि अस्ति तदग्रे वर्तते तदानीं दर्शयिष्य न्यायः न्यायानाम् आकारः कदाचित् एवमपि भवति न्यायः नाम तत्र सर्वत्र न्यायशब्दः स्यादेव इति नास्ति कुत्रचित् भवति यथा मया दर्शितम् आकाशमुष्टिहनन्यायः इत्यादिषु न्यायशब्दः भवति कुत्रचित् कानिचित् वाक्यान्येव न्यायात्मनः तिष्ठन्ति तथा वाक्यद्वयम् अर्थः समानः उभयोरपि वाक्ये भिन्ने न हि सुतीक्ष्णाः प्रसुधाः स्वं चेत्तुं प्रभव सुतीक्ष्णाः अपि असिधाः असिः नाम खड्गः असिधाः खड्गस्य
खड्गद आलाक्षण अभी असिधार असिधार अत्यंत तीक्षणा भवति चेदपि आत्मानमेव छेदति असिधारय असिधारमेव छेदितुं न शक्यते अन्यत् नहि सुशिक्षितोऽपि नटवटुः स्वस्कन्धमारुह्यति नृत्यति सुशिक्षितः नटवटुः कश्चन नटः सः अत्यन्तं शिक्षितः तस्य नाट्ये बहु अत्यन्तम् अत्यधिकं प्रावीण्यं वर्तते भवतु स्वकीयस्कन्धमेव आरुह्य सः नर्तितुं शक्नोति वा नास्ति किमपि बहु तत्र बहु सर्गः क्रियते घटस्योपरि नृत्यमिति कैश्चित् क्रियते हरिवाणनृत्य इत्यपि कुत्रचित् यक्षगाने कृतम् आसीत् तादृशाः बहवः प्रकाराः क्रियन्ते परन्तु स्वस्कन्धमारुह्य एव सः नर्तितुं शक्नोति वा नास्ति तस्मिन् अर्थे एतानि मनैव वाक्यानि व्यक्तिरात्मानं गन्तुं न शक्नोति न्यायद्वयमेव उपरिष्टाविद्यमान वाक्यद्वयम् अस्य अभिप्रायः अयमस्ति यत् कोऽपि अत्यधिकः बलिष्ठो वा भवतु अत्यन्तं बुद्धिमान् वा भवतु सः सर्वमपि कर्तुं न शक्नोति न हि सर्वः सर्वं जानाति इति लोके प्रसिद्धः ज्ञानं यः कोऽपि सर्वमपि ज्ञातुं न शक्नोति सर्वज्ञः इति भवितुं नार्हति अथवा सर्वशक्तः इति भवितुं नार्हति सर्वमपि कर्तुं शक्नोति सः पटुतमो वा भवतु बुद्धि अत्यन्त बुद्धिमत्तमो वा भवतु तेन कर्तुम् अशक्यानि कार्याणि कतिपयानि भवन्ति इत्येव तस्मिन् अर्थे कश्चित् विनोदप्रश्नः कस्यचित् आसीत् इति भगवान् सर्वशक्तः इति अस्ति इति कथ्यते तर्हि सः आत्महत्यां कर्तुं शक्नोति शक्नुयात् परन्तु नेच्छति किञ्चन सुभाषितं वर्तते तस्मात् सुभाषितादुत्पन्नं उत्पन्नः न्यायः एषः परिचयादवज्ञा इति लोके प्रसिद्धः कस्यचित् विषयस्य अत्यन्तं परिचयः भवति अत्यन्तं निकटः भवति तदानीं वयं कश्चित् अत्यन्तम् आश्रयः तदानीं तस्य वैशिष्ट्यं कदाचित् ज्ञातुं न जानीमः कित्तलगिडमद्दल्ल इति लोके कथ्यते अत्यन्तम् अत्यधिकः परिचयः यदा भवति तदानीं तस्य वैशिष्ट्यं वयं न जानीमः कदाचित् दूरस्थाः दूरतः पर्वतो रम्यः दूरस्थाः एव वयम् उत्तमाः इति ज्ञायते समीपे विद्यमानानां गुणान् वयं न जानीमः तस्मिन् अर्थे अयं श्लोकः अस्ति अतिपरिचयादवज्ञा भवति विशिष्टेऽपि वस्तुनि प्रायः विशिष्टेऽपि वस्तुनि विशिष्टमपि वस्तु विशिष्टमपि पदार्थः यदि अस्माकम् अत्यन्तं परिचितः भवति तदानीं वयं तस्मिन् विषये अवज्ञां प्रदर्शयामः तस्य दृष्टान्तं कथयति लोकप्रयागवासी उपस्नानं समाचरति प्रयागवासी लोकः अत्रत्याः जीवने एकवारं वा अहं काशीं गमिष्यामि गङ्गास्नानं करोम्यहम् इति प्रतिदिनं कथयित्वा कथञ्चित् धनसञ्चयनं कृत्वा कथञ्चित् प्रयागे मज्जनं करोति पुनः उत्तिष्ठामि वा न वा उभयमपि सन्तोषाय खलु प्रयागस्नानं सर्वेषामपि इष्टं जीवने सङ्कल्पः पुण्यप्राप्तिर्भवति गङ्गास्नानं तथैव प्रयागे एव यः वसति सः वर्षे एकवारमपि नद्यां स्नानं न करोति स्वगृहे कूपे एव स्नानं करोति एतत् सामान्यतः पश्यामः इदानीम् अत्यन्तं महाप्रसिद्धः देवालयः भवति देवालयसमीपे एव यः वसति अथवा देवालयस्य अर्चकः एव यः भवति सः प्रदक्षिणं न करोति सामान्यतः तथा भवति अतिपरिचय सर्वेषु क्षेत्रेषु एतत् अस्ति अतिपरिचया लवज्ञा इति प्रयागवासि कूपस्नानं न्याय अथवा अतिपरिचयादवज्ञा इति वाक्यमेव न्यायत्वेन प्रयुज्यते उभयम् पङ्कप्रक्षालनं न्यायः धर्मार्थं यस्य वित्तेन वरं तस्य निरीहत प्रक्षालनार्थिपङ्कस्य दूरादस्पर्शनं वरम् प्रक्षालनार्थ हि पङ्कस्य आदौ स्पर्शं कृत्वा पङ्कः नाम केसर् आदौ स्पर्शं कृत्वा तदनन्तरं तस्य प्रक्षालनात् दूरात् अस्पर्शनमेव अस्पृष्ट्वा स्थितिरेव श्रेयसे इति कथ्यते एतत् तस्मिंश्चित् प्रकरणे धर्मार्थं यस्य वित्तेन कश्चित् केषाञ्चित् भवति मया धर्मकर्माणि आचरणीयानि
धर्मकर्मसु दानमपि अन्यतमः दानं वा यज्ञः वा यदेतमपि धर्मकर्माणि इति कथ्यन्ते। दानं करणीयं चेत् धनं स्यात् खलु, यागः अनुष्ठेयः चेत् धनम् अपेक्षितम् इति धर्मार्थं यस्य वित्त इह वित्तस्य इह नाम इच्छा। धर्म धर्मकर्माणि अनुष्ठेयानि आचरणीयानि इति धिया यः धनम् इच्छति तस्य निरीहता एव वरम्। निरीहता, निरीहता नाम अनिच्छा, निर्गतः सः निरीहः, तस्य भावः निरीहता अनिच्छा इत्यर्थः। तन्नाम वित्त वित्तेच्छा अभावः एव वरम् इत्यर्थः। किमर्थं? यदि धनसम्पादनं करणीयं तत्र कथञ्चिदपि पापसंस्पर्शः भवति। भवान् धर्मसम्पादनार्थं धनं सञ्चेतुमिच्छति, धनं सम्पादनीयं चेत् पापं लिप्तमेव भवति, पुनः धर्मकर्माचरणेन तस्य पापस्य परिमार्जनं। तस्मात् धनसम्पादनस्य अभावः एव, धनं मास्तु, यावदस्ति तावता एव धर्मसम्पादनं वरम् इत्यभिप्रायेण कथ्यते। प्रक्षालनाभिपङ्कस्य दूरात् अस्पर्शनं वरम् इति ज्ञायः वेदे, तस्यैव पङ्कप्रक्षालनन्यायः इति कथ्यते। प्रिवेन्शन् इस् बेटर् देन् क्यूर् इति सामान्यतः अस्मिन्नेव अभिप्रायः भवति। व्याकरणेपि अकृतव्यूहाः वैयाकरणाः इति काचित् परिभाषा अस्ति, तस्याः परिभाषायामेपि अयमेव तत्र कौमुद्यां दीक्षितैः प्रक्षालनाधिपङ्कस्य दूरादस्पर्शनं वरम् इति वाक्यं प्रयुक्तमस्ति। पङ्गुबन्धन्याय, कश्चन पङ्गुः, यस्य पादः नास्ति सः पङ्गुः, यस्य दर्शनसामर्थ्यं नास्ति सः अन्धः। एता उभावपि ग्रामान्तरं प्राप्तुमिच्छतः। कश्चित् अन्धः, सः मार्गं न जानाति, ग्रामान्तरं प्राप्तुं न शक्नोति। अपरः पङ्गुः, सः मार्गं जानाति, द्रष्टुं शक्नोति, परन्तु गन्तुं न शक्नोति। तदानीम् उभौ सम्मिलितौ भूत्वा कञ्चित् उपायं कुरुतः। कः उपायः? पङ्गुः अन्धस्य स्कन्धयोरुपरि आरुह्य गच्छति। अन्धः पङ्गुं स्वस्कन्धे स्थापयित्वा गच्छति, सः पङ्गुः मार्गं वदति, लेफ्ट् रैट् इत्यादिकं सः वदति, अन्धः गच्छति, उभावपि गम्यस्थानं प्राप्स्यते। अस्मिन्नर्थे पङ्गुबन्धन्यायः अस्ति, यत्र परस्परसहकारेण उभयोरपि अर्थसिद्धिर्भवति, तस्मिन्नर्थे अयं न्यायः प्रयुज्यते। कदाचित् भवति, एकः प्रबलः राजा भवति, तं जेतुं प्रतिस्पर्धिनौ द्वौ राजानौ परस्परं युक्तौ भवतः, उभावपि एकाकित्वेन स्थितौ सत्याम् एतं राजानं जेतुं न शक्नुतः, अतः उभौ सम्मील्य एतं राजानं सम्मुखीकुर्वन्ति। तस्मिन् सङ्गे पङ्गुबन्धन्यायः, अन्धपङ्गुन्यायः विद्यते। अन्यानि त्रीणि उदाहरणम् अन्ये त्रयः न्यायाः समाने अर्थे विद्यन्ते, पिशाचानां पिशाचभाषया एव उत्तरं देयम्। यक्षानुरूपो वै शठं प्रति शाक्यं, पिशाचानां पिशाचभाषया एव उत्तरं देयम्। वस्तुतः अस्माकं स्वभावः उत्तमः स्यात्, सात्विकः स्वभावः स्यात्, वचने वा क्रियायां वा सर्वत्रापि स्यात्, परन्तु केचन तादृशाः सन्ति ते एतां भाषां नावगच्छन्ति, तेषामेव भाषा अपेक्षिता। सा भाषा का इति भवन्तः जानन्ति एव, ततः न वदामि, अतः कथ्यते। तन्नाम तेषां स्वभावः तादृशः भवति, सौम्यस्वभावेन वयं तान् समाश्वासयितुं वा अथवा किमपि अङ्गीकारयितुं वा न शक्नुमः। तदानीं तेषामेव मार्गेण, गणितमार्गेण वा केनचित् मार्गेण ते अस्माभिः स्वपथम् आनेतव्याः भवन्ति। तस्मिन्नर्थे पिशाचानां पिशाचभाषया एव उत्तरं देयम् इति ज्ञायते। यक्षानुरूपो बलिः, यादृशः यक्षः तादृशो बलिः इति कथ्यते। यक्षः सात्विकः चेत् बलिरपि सात्विकः क्रियमाणः बलिः, यक्षः इति तामसः तर्हि कुक्कुटो वा किमपि देयं भवति, ज्ञायते खलु प्रायः भूताराधनमित्यादिकं यत्र भवति तत्र कुक्कुटाः दीयन्ते बलिहरणं दीयन्ते। सात्विकः चेत् सात्विकमेव भवति,
ఆహారం సాత్వికమైనది పంచగజ్జ ఇత్యాదికృతి గేతే తేనేవ సహయక్షః తృప్తిః ఇది తామసః భవతి తర్హి తాదృశమేవ తామసాహారః ఏవ దేవదేయః భవతి అయం అభిప్రాయ కస్యాపి అభిప్రాయః స ఏవ ఏ తామసికాః జనాః భవంతి తామసాః జనాః భవంతి తేషాం విషయే అస్మాభిరపి తామస మార్గేణేవ వ్యవహర్తవ్యం భవతి సాత్విక మార్గేణ వయం వ్యవహర్తుం న శక్నుమః ఇతః అభిప్రాయః शहं प्रतिशत ये वंचका तां यदि वंचना करणीय है लक्ष्य अस्माकं शुद्धं स्यात् तदर्थं वंचकत्व वंचकानां विषये यदा व्यवहारं कुर्मः वंचना करणीय नाम अस्माभिः दोषः आचरणीयः अथवा अमार्गः आचरणीयः इति लक्ष्यं शुद्धं स्यात् अधर्माचरणं न मार्गः अधर्मः स्यात् परन्तु अस्माकं गम्यं धर्म्यं स्यात् तथा चेत् शहं प्रतिशत मंदं गच्छन्ति परन्तु निरंतर परिश्रमेण स्वगम्यं प्राप्नुयुः अतः कस्यापि मनुष्यस्य अशक्यं कार्यमिति नास्ति सामर्थ्यम् अल्पं वर्तते चेदपि निरंतर प्रयत्नः क्रियते चेत् सः गम्यस्थानं प्राप्तुं शक्नोति एव इत्यर्थे द्विपीलिकायति न्यायः इति यस्य सामर्थ्यं मध्यमं गम्यं स्थानं प्राप्तुं शक्नोति इत्यर्थे मर्कटगति न्यायः इति मर्कटः बन्धनं कृत्वा आगच्छति यस्य मध्यमं सामर्थ्यं सः निरन्तरपरिश्रमेण स्वगम्यं स्थानं प्राप्तुं शक्नोति इत्यर्थे मर्कटगति न्यायः इति यस्य अत्यधिकं सामर्थ्यं सः शीघ्रं गम्यं स्थानं प्राप्तुं शक्नोति इत्यर्थे विहङ्गमगति न्यायः इति पक्षिणः अधिकं सामर्थ्यं भवति पक्षिणः तानि शीघ्रमेव निरन्तर प्रयत्नेन शीघ्रमेव प्राप्तुं शक्नोति अतः त्रिषु अर्थेषु त्रयः न्यायः प्रसिद्धः अपरन्यायः प्रधानमल्लविवरणन्यायः मल्लयुद्धे कस्यचित् आस्थाने राज्ञः आस्थाने कश्चन मुख्यमल्लः तत्र तस्मिन् राजास्थाने मल्लयुद्धं जातं तत्र कश्चन यः जयी वर्तते तम् अपरस्मात् देशादागतः कश्चन मल्लः तमेव यदि जयति तर्हि अवशिष्टानां मल्लः अवशिष्टैः मल्लैः सह युद्धस्य प्रसङ्गः नास्ति प्रधानमल्लः यदि पराजितः तर्हि अन्ये सर्वेपि मल्लाः पराजिताः इत्येव इत्यर्थः सर्वत्रापि स्पर्धासु तथैव भवति खलु यस्य येन अन्ते पदकं प्राप्तं भवति सः तत्र स्पर्धायां विद्यमानैः सर्वैः सह स्पर्धां कृत्वा प्राप्य इति नास्ति तत्र क्वार्टर् फैनल् इति भवति तत्र क्वार्टर् फैनल् मध्ये यः पराजितः भवति तेन सह जयी स्पर्धां कृतवान् स्यादेव इति नास्ति परन्तु क्वार्टर् फैनल् मध्ये यः पराजितः तं यः जितवान् तं एषः पराजयते चेत् सोऽपि पराजितः इति अर्थतः सिद्ध्यति अस्मिन् अर्थे प्रधानमल्लनिवर्तनन्यायः इति सामान्यतः शास्त्रेषु पूर्वपक्षेषु सिद्धान्तिनः ये भवन्ति ते पूर्वपक्षेषु मुख्यं पक्षं यदि परास्तं कुर्वन्ति तर्हि अमुख्याः ये पक्षाः सन्ति तेषां विषये पुनः वक्तव्यं नास्ति इति अभिप्रायेण प्रधानमल्लनिवर्तनन्यायः शास्त्रेषु प्रयुक्तः अपरः न्यायः बकबन्धनन्यायः प्रसिद्धमेतत् बकपक्षी तस्य बन्धनं कथं करणीयम् इति पृच्छति कश्चित् अपरः अत्यन्तं बुद्धिमान् सः वदति प्रातः बकपक्षी सरस्तीरे भवति सरसः तीरे भवति तदानीं तस्य शिरसि नवनीतं स्थापनीयं तदनन्तरं यथा यथा आतपः वर्धते तथा तथा नवनीतं एतद् द्रवति तदा तत् न पश्चात् किञ्चित् अनन्तरं तत् नवनीतं तस्य बकस्य अक्ष्मोः पुरतः नवनीतेन तस्य अक्षि प्रतिबद्धं भवति तदानीं बकः अस्मान् द्रष्टुं न शक्नोति वयं पुरतः गच्छामः तदानीं गृह्यताम् इति कश्चित् वदति
उपायः साधुतु न भवति किमर्थं यदा नवनीतं स्थापयामः तदा एव ग्रहीतुं शक्यते खलु पुनः नवनीतं स्थापयित्वा मध्याह्नपर्यन्तं प्रतीक्षां कृत्वा तदनन्तरं किमर्थं बन्धनम् अतः कदाचित् केचित् ब्रिलियण्ट् ऐडियास् ये यच्छन्ति भवतः ऐडिया मकबन्धनमेव अस्ति इति प्रयुज्यते तस्मिन्नर्थे ऐसन्यायस्य भिक्षु नाम संन्यास भिक्षु परिव्राट कर्मन्दि इत्यादि कोश भिक्षु नाम परिव्राट संन्यास सः इतस्ततः संचरति एकस्मिन् दिवसे किमपि प्राप्य कश्चन भिक्षु किञ्चन गृहं गत्वा अद्य रात्रौ अत्र अहं स्थास्यामि अनुमतिः दीयते तिष्ठति तदनन्तरं श्वः प्रातः यदा भवति स्नानादिकं कृत्वा गमिष्यामि सन्ध्यावनादिकं कृत्वा गमिष्यामि सन्ध्यावनमिदा जातं मध्याह्नं भुक्त्वा गमिष्यामि एवमेव सः एकैकं राजम् उत्पाद्य सः तत्रैव तिष्ठति गृहजनाः गच्छ इति वक्तुमपि सन्न्यासी वर्तते यदि यदि शपति तर्हि मम आगतिरिति सः गृहजनाः अपि गच्छ इति वक्तुमपि न शक्नुवन्ति एतादृश केचन तादृशाः भवन्ति किञ्चित् अवकाशः प्रदत्तश्चेत् गुस्ताः इति अस्ति संस्कृते तस्मिन् अर्थे धातुः कोऽपि मया न बद्ध नुसुळुद् इति कथ्यते हिन्दीभाषा संस्कृते किञ्चित् अमार्गेण प्रविशति इति किमपि मार्गान्तरेण प्रयुक्तम् इति मन्ये धातुः न लभ्यते घुसति इति किमपि नूतनम् उत्पादयति यदि अमार्गे कमेण्ट् प्रविशति यदि कश्चित् तर्हि तदनन्तरं सः तत्रैव अष्टबन्धप्रतिष्ठापनं कृत्वा तिष्ठति न गच्छति तादृशाः कतिपये भवन्ति समाजे वयं पश्यामः तादृशाः विषये भिक्षुपादप्रधारणन्यायः वक्तुं शक्यः अपरः न्यायः भौतविचारन्यायः भूतस्य इदं भौतं केषाञ्चित् वादः पुनः तत् समर्थकरूपेण दीयमानाः युक्तयः असङ्गतः भवति तादृशानां विचारस्य भौतविचारं न्यायः इति कथ्यते तत्र कश्चन दृष्टान्तः अस्ति उदाहरणं वर्तते किञ्चित् कश्चित् राजद्वारम् आगच्छति राजद्वारे कश्चन गजः तिष्ठति घण्टानादं कुर्वन् कश्चन घटः गजः तं दृष्ट्वा एषः चिन्तयति गजः कृष्णवर्णः भवति तं दृष्ट्वा एषः चिन्तयति ओहो मम पुरतः मेघः एव गर्जनं कुर्वन् अस्ति वा इति सः चिन्तयति एषः मेघः एव गर्जनं कुर्वन् अत्र मम पुरतः आगतः अस्ति किञ्चिदनन्तरं न एषः मेघः नास्ति इति निश्चयं किमर्थं यदि मेघः स्यात् तस्य चत्वारः स्तम्भाः भवितुं नार्हन्ति तेन मेघः न इति वक्तुं या युक्तिः प्रदर्शिता तत्र वस्तुतः पुरतः स्तम्भाः न सन्ति मेघस्य चतुरः पादान् दृष्ट्वा सः एते स्तम्भाः इति भ्रान्ति तस्य तेन प्रतिपादितः यः वादः तत्र दीयमाना युक्तिः उभयोपि असङ्गतः अपरं विकल्पं सः पश्यति न एतत् नास्ति राजद्वारे श्मशाने च यस्तिष्ठति स बान्धवः राजद्वारे एषः अस्ति तर्हि मम बान्धवो माम् अनुक्त्वा एषः आगतो वा इति चेत् इति एकवारं पुनः निश्चिनोति एषः मम बान्धवः तदनन्तरं न एषः मम बान्धवः नास्ति किमर्थं यदि बन्धुः तर्हि सः दण्डं बीजयन् न तिष्ठति दण्डः नाम ताडयति लगुड दण्डं बीजयन् न तिष्ठति वस्तुतः दण्डः नास्ति गजस्य शुण्डा या वर्तते पुरतः शुण्डामेव दण्डं मत्वा सः वदति तान् बन्धुः दण्डं विजयं न तिष्ठति इति सः एवम् असङ्गताः असङ्गता विचारसरणी तत्र उच्यमानाः युक्तय बौद्धविचारः न्यायः केचन गुरुजिनः भवन्ति अस्मिन् काले तेषां तैः कथ्यमानाः प्रलयः भवति इति वा अग्रिमेषु पञ्चसु वर्षेषु विवाहयोग एव नास्ति इति वा तत्र पुनः युक्तिं वदन्ति एकः ग्रहः बङ्गालपल्ली उपरि तिष्ठति अपरः इत्यादिकाः युक्तिः वदन्ति
वस्तुतः तैः प्रतिपाद्यमानः सिद्धान्तः तत्र उच्यमाना युक्तिः उभयमपि असङ्गः तादृशेषु अयं न्यायः सम्यक् युज्यते भौतविचारः अपरं वर्तते मधु पश्यसि दुर्बुद्धे प्रपादं नान पश्यसि मधु यत्र मधुसञ्चयः यत्र भवति तत्र सामान्यतः अधः गर्तः केऽपि तत्र गन्तुं न गच्छेयुः इति गर्तं कृतवन्तः कश्चित् यदि मधु पश्यन् तत् मधु स्वीकर्तुं यदि कश्चित् गच्छति तर्हि सः प्रपाते पतिष्यति कदाचित् किमपि अस्माकम् अभिलषितं वस्तु प्राप्तुं वयं गच्छामः तत्र तेन या विपत् सम्भवति तां विपत्तिं न गणयामः तस्मिन्नर्थे एतत् कथ्यते मधु पश्यसि दुर्बुद्धे प्रपादं नानु पश्यति महाभारते वनपर्वणि विद्यमानः श्लोकः मधु प्रपश्यन्ति मधु प्रपादं यद्यूतमालव्य हरन्ति राज्यं कौरवाणां विषये कथ्यते ते केवलं राज्यलिप्सवः सन्ति एतत् एतत् राज्यमिति यद्वर्तते एतत् अत्यल्पं प्रयोजनं तेन तेषां महति विपत्तिर्भविष्यति मरणानन्तरम् इदानीं पापसञ्चयं कुर्वन्तः ते पापकूपे निपतन्तः सन्ति एतत् ते नावगच्छन्तः सन्ति राज्यलुब्धाः ते एवं विपत्तिः या सम्पत्स्यते अनेन या विपत्तिः सम्पत्स्यते तां विपत्तिं ते नावगच्छन्तः सन्ति इति विषये तत्र कथ्यते महाभारते वनपर्वणि सामान्यतः तथा संसारसुखेषु विषयसुखेषु ये अनुरासक्ताः भवन्ति ते तदर्थं यान् अमार्गान् आश्रयन्ते तेभ्यः जायमानं पापसञ्चयं ते नावगच्छन्ति दुर्मार्गान् आश्रयन्ते तेन इदानीं क्षणिकं किमपि मधु प्राप्तं भवति परन्तु तेन अग्रे तु तेषां महति विपत्तिरेव महान् अनर्थः एव सम्पत्स्यते इत्यस्मिन् अर्थे अयं नाम देहलीपन्यायः मध्यमणिन्यायः काकाक्षिगोलकन्यायः इति त्रयः अपि न्यायाः सामान्यतः एक एव शब्दः यदि उभयत्रापि अन्वयं वाक्यद्वये अन्वयं प्राप्नोति तस्मिन्नर्थे प्रयोजनं देहलीपन्यायः इति देहली नाम हुस्तिल् इति उच्यते गृहे मध्य वाक्यप्रकोष्ठः अन्तःप्रकोष्ठः मध्ये विद्यमानः प्रदेशः देहलीति देहल्यां दीपः न्यस्तश्चेत् सः दीपः गृहस्य अन्तः अपि प्रकाशयति बहिरपि प्रकाशयति इति दीपस्य उभयत्र सम्बन्धः मध्यमणि न्यायः इति मध्ये विद्यमानस्थाले कण्ठभागे मध्ये कश्चन मणिः भवति सः मणिः वामपार्श्वमपि भूषयति दक्षिणपार्श्वमपि भूषयति तस्य मणेः उभयत्र सम्बन्धः काकाक्षिगोलकन्यायः काकस्य अक्षिगोलकं यदस्ति तद् एकमेव इति कथ्यते वस्तुतः अक्षिद्वयं भवति गोलकमेकमेव तद् अत्र द्रष्टव्यं चेत् सः गोलकः एव अत्र एकस्यैव अक्षिगोलकस्य उभयत्र प्रसारः अत्र द्रष्टव्यं चेत् तद् अक्षिगोलकम् अत्र आगच्छति अत्र द्रष्टव्यं चेत् तद् तत्र गच्छति एवम् एकस्यैव अक्षिगोलकस्य उभयत्र प्रसारः भवति तेन काकः द्रष्टुं प्रभवति इति एकस्य वाक्ये कदा कुत्रचित् वाक्येषु एकस्यैव उभयत्र अन्वयः कर्तव्यः भवति तत्र एते त्रयोपि न्यायाः कथ्यन्ते मर्कटकिशोरन्यायः मार्जारकिशोरन्यायः इति द्वौ भक्तिविषये प्रसिद्धौ एतौ न्यायौ मर्कटशिशोरन्यायः मर्कटजातौ माता शिशुः मातरं दृढं गृह्णाति मर्कटः इतस्ततः लङ्घते यदि शिशुः दृढं गृह्णाति तर्हि शिशुः रक्षितः भवति शिशुः यदि बन्धनं किञ्चित् श्लथीकरोति तर्हि पतिष्यति यत्र शिशोः दायित्वं स्वरक्षणे शिशोः दायित्वं वर्तते यदि सम्यक् गृह्णाति तर्हि माता तं शिशुं गम्यस्थानं प्रापयति स्वकीयरक्षणम् आत्मना एव कर्तव्यं मर्कटविषये एवञ्च यः स्वकर्माणि यः भक्तः स्वकर्माणि अनुतिष्ठन् वर्णाश्रमधर्मान् धर्मकर्माणि अनुतिष्ठन् भगवन्तं भजते
तस्य मर्कट किशोर न्याय इति तं भगवान लक्ष्मण उभयत्रापि भगवत भक्ते हे प्रकार उभयत्रापि भगवान लक्ष्मण तत्र एकः प्रकारः एकेश अपरः प्रकारः मार्जार किशोर न्याय मार्जार गारु मार्जारः एव मातरं शिशुः एव मातरं गृह्णाति न माता एव शिशुं गृह्णाति शिशुः निश्चिन्तः माता अस्ति मम योगक्षेमादिकं सर्वं पश्यति मार्जारः यत्र कुत्रापि गच्छतु शिशुं गृहीत्वैव गच्छति यत्र भक्तः सर्वं दायित्वं भगवते एव निक्षिप्य निश्चिन्तः भवति तत्र अयं सर्वधर्मान् परित्यज्य आमेकं शरणं व्रज इति गीतायां शरणागति सर्वधर्मान् परित्यज्य विभीषणः महाभारते रामायणे प्रसिद्धः सः सर्वत्र प्रादुर्धर्मः कुलधर्मः सर्वं परित्यज्य रामं शरणं पदम् सः मार्जारकिशोरन्याये युज्यते कृतक्षौरस्य नक्षत्रप्रतीक्षा तस्मिन्नेव अर्थे मुण्डितशरतः नक्षत्रान्वेषणम् कश्चित् प्रातः गत्वा क्षौरं कृत्वा आगतः तदनन्तरं अद्य किं नक्षत्रं कः भागः का तिथिः अद्य योग्यं दिनम् अस्ति वा न वा इति तदनन्तरं चिन्तयति कृतक्षौरस्य कृतं क्षौरं येन सः कृतक्षौरः तदनन्तरं चिन्तयति अद्य अमावास्या अस्ति मुण्डितशिरसः नक्षत्रान्वेषणम् अर्थः समानः उभयत्रापि न्यायः केचित् सहसा कार्यं कुर्वन्ति तदनन्तरं एतत् युक्तं वा न वा इति अनन्तरं विचारं कुर्वन्ति अनन्तरं स्वयं विचारं कुर्वन्ति वा अन्यान् पृच्छन्ति वा किमपि यत्र भवति तत्र कृतक्षौरस्य नक्षत्रप्रतीक्षा इति प्रायः निर्गते नीरे सेतुमेषा चिकीर्षति इति ललितालङ्कारस्य एक किञ्चित् उदाहरणं वर्तते निर्गते नीरे जलं गतं भवति तदनन्तरं सेतुम् एषा चिकीर्षति तदनन्तरं सेतुबन्धनाय चिकीर्षति किम् अभयोगः पूर्वं खलु सेतुबन्धनं करणीयं तदानीं जलं रक्षितं भवति जलं सर्वं गतं तदनन्तरं यदि कर्तुं करोतु तर्हि अयमेव यावच्छः तावती शिरोव्यथा मम शिरोव्यथा कदा समाप्ता भवति मम समस्या कदा समाप्ता भवति इति चेत् यावत् शिरः यावत्पर्यन्तं शिरः भवति शिरो यथा भवति एतत् समस्याना समस्यातः मुक्तिः अपेक्षिता चेत् शरीरात् मुक्तिः अपेक्षिता यावत्पर्यन्तं वयं संसारसुखेषु रक्ताः भवामः तदानीं सांसारिकाणि तापत्रयाणि भवन्ति यदा संसारव्यवहारात् सन्यासं स्वीकुर्मः तदानीं सांसारिकसमस्याः इत्यादिषु वेदान्तपरेषु अर्थेषु यावच्छः तावती शिरोव्यथा कदाचित् केचन वदन्ति मम कासः सर्वदा तर्हि नासिकाच्छेदः क्रियते यावत्पर्यन्तं नासिका भवति तावत्पर्यन्तम् एतदस्ति रज्जुसर्पन्याय एतत् अद्वैतवेदान्ते अत्यन्तं प्रसिद्धं रज्जुं दृष्ट्वा सर्पभ्रान्ति रज्जुं दूरतः विद्यमानं रज्जुं दृष्ट्वा सर्पः इति भ्रमति कश्चित् किञ्चित् अनन्तरं यदा सः जानाति रज्जुं दृष्ट्वा सर्पः इति भ्रान्तः भवति किञ्चित् अनन्तरं एषः सर्पः न रज्जुरेव इति यदा बाधज्ञानं भवति तन्नाम वास्तविकं ज्ञानं यदा भवति तदानीं पूर्वम् उत्पन्ना भ्रान्तिः इति ज्ञायते लोकेऽपि तथैव कदाचित् मित्रविषयेषु अपि मित्रविषयेषु अपि सः मयि मम विषये अन्यायम् आचरितवान् अस्ति इति कदाचित् आदौ भ्रान्तिर्भवति तदनन्तरं वास्तविकं यदा वास्तवं यदा जानीमहे तदानीम् अस्माकं रज्जुसर्पन्याये प्रवेशार्थः वरमद्य श्वो मयूर श्वः मयूरः लप्स्यते कश्चित् पक्षिणमिच्छति कपोतो वा मयूरो वा कपोतः लघुपक्षी अस्ति मयूरः अत्यन्तम् आकर्षकः महान् पक्षी अस्ति श्वः मयूरः लप्स्यते अद्य कपोतं कश्चित् आगत्य पृष्टवान् स्वीकरोतु न न मम श्वः मयूरः लप्स्यते कपोतः मास्तु इति प्रेषयति श्वः मयूरः नागतः उभयमपि नास्ति
इत्यर्थः सिद्धः। अतः श्वः सांशयिकं, श्वः यत् लप्स्यते तत् सांशयिकं, तत्र निश्चयः नास्ति, श्वः यत्र तत् लप्स्यते एव इति निश्चयः नास्ति। तादृशप्रसङ्गे इदानीं यत् लब्धं तदस्माभिरादौ स्वीकर्तव्यं, तदनन्तरं यत् श्वः लब्धं तर्हि लाभः, नो चेत् लब्धस्य परित्यागः अस्माभिः न करणीयः इत्यर्थः। वरं सांशयिकान्निष्कात् इति कश्चन अन्यः न्यायः अपि अस्ति, तस्मिन्नेव सूचीकटाः एषः प्रसिद्धः। कश्चित् ताम्रसम्बद्धं कर्म यः करोति, क्रियाः करोति, तं प्रति एकः आगत्य कटाः, कटाः महान् भाण्डः कर्तुम् आभूवत्, एकः आदौ आगत्य ततः अनन्तरम् आगत्य सूचि लघ्वी सूचि निर्मातव्या इति वदति। इदानीम् एषः किम् आदौ करोति? सूची लघ्वी लघुक वस्तुतः प्रथमं फर्स्ट् प्रिफरेन्स् द्वारा कटाहस्य देयं वस्तुतः, परन्तु कटाहस्य निर्माणे चत्वारि वा पञ्च वा दिनानि अपेक्षितं, सूची तु इदानीमेव कृत्वा दातुं शक्यते। तर्हि किमर्थं सूचीं यः अपेक्षते तस्मै चतुर्णां वा पञ्चानां वा दिनानां प्रतीक्षा शिक्षा दण्डः किमर्थम् इति धिया, सः सूचीमेव आदौ निर्माय ददाति, तदनन्तरं कटाहं पश्यति। एवं कदाचित् लघुकर्म यद्भवति तदातु वयं कुर्मः, महत्कर्म तथैव सामान्यतः पि एच् डि समाप्तौ एषः समस्या अद्य एकम् आर्थिकं लेखनीयमिति अग्रिमसप्ताहे देयं, तद् लिखित्वा समापयामि, तदनन्तरम् अन्यदेकं किमपि, एवमेव प्रतिदिनं विद्यालयसम्बद्धाः वा किमपि भवति, पि एच् डि स्वीकर्तुं महदस्ति खलु, एतत् अद्यैव समापयितुं न शक्यते, अन्यत् लघु एतदस्ति तत् समापयामि, पि एच् डि समाप्तव्यं न भवति। एवं सूचीकथाः लोकेपि एतादृशः व्यवहारः अस्ति, सामान्यतः यदि द्वित्रा वयम् आगताः भवन्ति तस्य किञ्चित् लघुकार्यमस्ति तत् कृत्वा समाप्य प्रेषयामः, भवान् किञ्चित् तिष्ठति लायर्स् वा वैद्याः वा तथा कुर्वन्ति। भक्षिते किल शने वशान्तो व्याधि प्रसिद्धः। रोगशमनार्थं लशुनभक्षणं करणीयमिति कथ्यते, कश्चित् वैद्यः उक्तवान् इति चिन्त्यते। वस्तुतः लशुनभक्षणं शास्त्रे निषिद्धम्, अशास्त्रीयं कर्म करणीयं वर्तते। किमर्थं? व्याधिशमनार्थं, किमपि प्रयोजनं साधयितुम् अशास्त्रीयं कर्म करणीयम् आपतितम्। लशुनं विभिन्न अशास्त्रीयं कर्म आचरणीयं भवति, सः अस्तु वैद्येन उक्तमस्ति कथञ्चित् खादिष्यामि इति सः खादति, तथापि न शान्तो व्याधि। भक्षितेपि लशुने, लशुनं भक्षितवान् तथापि व्याधिः न शान्तः, रोगस्तु न शान्तः, अकर्म आचरितवान् अस्मि फलं तु न प्राप्तम्, इतोपृष्टः ततोपृष्टः इति स्थितिर्भवति। कदाचित् तथा भवति अस्माकं, वयं किमपि केनचित् कयाचित् लिप्सया लाभेच्छया किमपि अकार्यं कुर्मः, परन्तु तदपि न भवति, तत् प्रयोजनं न सिद्ध्यति, अधर्माचरणं कृतं भवति, तादृशेषु प्रसङ्गेषु वयं न हि निन्दा न्याय, न्यायस्य आकारः एव अस्ति, न हि निन्दा निन्द्यं निन्दितुं प्रवर्तते अपि तु स्तुत्यं स्तोतुं। कदाचित् केषुचित् वाक्येषु निन्दा दृश्यते कस्यचित्, परन्तु तत्र निन्दायां तात्पर्यं न भवति, वक्तुः अभिप्रायः निन्दायां न भवति, परन्तु स्तुत्यस्य स्तोत्रे भवति। सामान्यतः लौकिकम् उदाहरणं वदामि, काचित् चित्रनटी वा काचित् दृष्ट्वा तस्याः सौन्दर्यं वर्णयितुं कश्चित् वदतु, अत्यन्त अप्रतिमा सौन्दर्यी वर्तते, रम्भयन्तु इवळ काले गच्छतु इति वदन्ति, लोके इयम् इदं वाक्यमस्ति, रम्भा सुन्दरी न इति नार्थः, रम्भेन इवळ काले गच्छबेक् इत्यत्र इति उक्तं चेत् रम्भायाः निन्दा भवति खलु, अप्सरसा रम्भायाः निन्दनं कृतं, परन्तु तस्य वक्तुः तात्पर्यं कुत्र वर्तते? पुरतः विद्यमानाया अस्ति एषा अप्रतिमसुन्दरी इति कथने तात्पर्यम्। अन्यदपि प्रसिद्धं मम शास्त्रविषयस्य श्लोके एव अस्ति, अप्रत्यक्षाणि शास्त्राणि विवादास्तेषु केवलं,
प्रत्यक्षं ज्योतिषं शास्त्रं चन्द्रार्गौ यत्र साक्षिणौ इति कश्चन श्लोकः प्रसिद्धः। अप्रत्यक्षानि शास्त्राणि अन्यानि शास्त्राणि सर्वाणि अप्रत्यक्षानि, अतः तेषु केवलं विवादः सर्वदा वाक्यार्थाः भवन्ति, विवादाः भवन्ति, निर्णयः भवति। प्रत्यक्षं ज्योतिषं शास्त्रं किमर्थं चन्द्रार्गौ यत्र साक्षिणौ, चन्द्रार्गौ प्रत्यक्षो विद्येते तौ आधारीकृत्य प्रवृत्तं शास्त्रमपि प्रत्यक्षम् इति वाक्यं वदति। अस्य वाक्यस्य अभिप्रायः कः? अन्यानि शास्त्राणि अन्येषां शास्त्राणां निन्दायां तात्पर्यं नास्ति। वस्तुतः पूर्वार्धं पूर्वार्धं पश्यामः चेत् शास्त्रान्तराणां निन्दा कृता इति दृश्यते। अन्योपि कश्चन श्लोकः अस्ति, अन्यानि शास्त्राणि विनोदमात्रं न तेषु किञ्चित् व्यवहारसिद्धिः, चिकित्सित ज्योतिष मंत्रवादाः पदे पदे प्रत्ययमावहन्ति इति श्लोकः। अन्यानि शास्त्राणि विवादमात्रं विनोदमात्रं इति वा विवादमात्रं इति स्पष्टं नास्ति, उभावपि अर्थौ न तेषु किञ्चित् व्यवहारसिद्धिः, लोके तेन प्रयोजनं नास्ति। चिकित्सित ज्योतिष मंत्रवादाः तृतीयं तु सर्वेषां प्रसिद्धं पदे पदे प्रत्ययमावहन्ति, पदे पदे प्रतिपदं दिने दिने अस्माभिः अनुभूयते, तस्य सत्यत्वम् अनुभूयते इति कथयन्ति। अत्रापि वस्तुतः अन्येषां शास्त्राणां निन्दायां तात्पर्यं नास्ति, अपि तु इदानीं यत् शास्त्रं वर्तते ज्योतिषं वा एतत् चिकित्सित आयुर्वेदशास्त्रं वा तस्य वैद्यशास्त्रं वा तस्य स्तुतौ तात्पर्यम् अस्ति। आम्रादृष्टः गोविदाः केचित् तादृशाः भवन्ति, कस्मिंश्चित् विषये वयं प्रश्नं कुर्मः सः अन्यदेव वदति, पृष्टस्य विषयस्य उत्तरं नागच्छति। अतः आम्रान् पृष्टः, आम्रवृक्षविषये, आम्रः इति पुल्लिङ्गे प्रयोगः आम्रान् इति, आम्र इति पुंसि प्रयोगश्चेत् आम्रवृक्षवाचकः, आम्रम् इति नपुंसकं चेत् फलवाचकः। अत्र आम्र कश्चित् आम्रवृक्षः कथं भवति इति कश्चित् पृच्छति, सः गोविदावृक्षस्य वर्णनं करोति, गोविदावृक्षः तथा भवति एवं भवति इति वदति। प्रश्नस्य योग्यमुत्तरं यदि कश्चित् न वदति तर्हि आम्रान् पृष्टः गोविदाराः दृष्टे इति न्यायः, पृष्ठताडने दन्तभङ्गः इति अयमेव न्यायः, अस्मिन्नेव न्यायः। पृष्ठताडने, पृष्ठं नाम बेन्नु बेक्, तत्र ताडनं कृतं चेत् दन्तभङ्गः, कार्यकारणभावः एव नास्ति। पृष्ठताडनं कृतं चेत् पृष्ठस्य वेदना स्यात्, अथवा कपोल मोक्ष कपालमोक्ष कृतश्चेत् तदानीं दन्तभङ्गस्य तु प्रसक्तिरस्ति, पृष्ठताडने दन्तभङ्गः इति न भवति। कार्यकारणयोः एतन्नास्ति, कार्यकारणभावः तयोर्नास्ति, तस्मात् पृष्ठताडने दन्तभङ्गः इति कार्यकारणयोः विषये अलङ्कारशास्त्रे अङ्गीकृतम् असङ्गति अलङ्कारः इति अङ्गीकृतं, कार्यकारणं कार्यं कारणं चेत् एकत्रैव न भवति, तर्हि असङ्गति अलङ्कारः इति अङ्गीकृतं। विषं जलधरैः पीतं मूर्छिताः पथिकाङ्गः इति कथ्यते, विषं जलधरैः पीतं, जलधरा मेघाः विषं पीतवन्तः, पथिकाङ्गनाः मूर्छिताः, पथिकस्त्रियः मूर्छिताः वाक्यस्य अर्थम् एतद् असङ्गतं। येन विषं पीतं सः म्रियेत, तस्य अर्थः कः? विषमित्यस्य जलमित्यर्थः, मेघाः जलं पीतवन्तः, पथिकाङ्गनाः मूर्छिताः, मेघाः जलं पीतवन्तः नाम मेघाः यदा आगताः आषाढस्य प्रथमदिवसे मेघमाश्लिष्टसामिति कथ्यते, यदा वृष्टिकालः आरभ्यते तदानीं पथिकाङ्गनाः विरहवेदनाम् अनुभवन्ति, पतिः कदा आगच्छति इति प्रतीक्षमाणाः भवन्ति, प्रतीक्षारताः भवन्ति इत्यर्थे सः श्लोकः युज्यते, तत्र युज्यते। घटाय उन्मीलितं चक्षुः पटं किं नावलोकयेत्, घटाय उन्मीलितं चक्षुः, घटं द्रष्टुम् उन्मीलितं चक्षुः, पटं किं नावलोकयेत्, तत्र घटस्य समीपे एव कश्चन पटः अस्ति, पटं न पश्यति वा? पश्यत्येव, अवश्यं पश्यति। कदाचित् एकं प्रयोजनम् उद्दिश्य किमपि कर्म कृतं चेत् तेन सह अन्यान्यपि लघूनि प्रयोजनानि सिद्ध्यन्ति, अन्यान्य प्रयोजनानि सिद्ध्यन्ति, तस्मिन्नर्थे घटायोन्मीलितं चक्षुः पटं किं नावलोकयेत्। कदाचित्
काव्य रसास्वादन कर्तुं किमपि काव्यं पठामि तदानीं शब्दस्य नूतनस्य शब्दस्य ज्ञानं भवति नूतनस्य अलङ्कारस्य ज्ञानं भवति एवम् अन्येपि अन्यानि प्रयोजनानि सिद्ध्यन्ति एवं यदुद्दिश्य वयं प्रवृत्तिं कुर्मः तेन सह अन्यान्यपि अत्र प्रयोजनानि सिद्ध्यन्ति तत्र घटायोमीलितं चक्षुः पटं किं नावलोकये इति ज्ञातुम् इच्छति सर्वदाशयसूत्रे अर्थं त्यजति पण्डितः कदाचित् सर्वनाशः सम्पन्नः निश्चितं किमपि नशिष्यते इति निश्चितं तदानीं किमपि काम्प्रमैस् कृत्वा अर्धं वा रक्षितुं यत्नः क्रियते तत् प्रापर्टि सम्बद्धेषु विवादेषु एतादृशं भवत्येव सर्वत्र सामान्यतः एवं भवति लोके भवति सर्वनाशः यदा समुत्पन्नः सर्वमपि नश्यति इति यदा स्थितिं भवति तदानीं काम्प्रमैस् कर्तुं प्रवृत्तिं कुर्मः अन्यथा काम्प्रमैस् कर्तुं प्रवृत्तिं न यदा किमपि न शिष्यते तर्हि किञ्चित् वा तिष्ठतु शिष्यताम् इति धिया एतद् भवति सर्वनाशयसूत्रे अर्धं त्यजति पण्डितः अन्ते रण्डा युवा पश्ये राधावेव कुतो न रण्डा शब्दस्य विधवा इत्यर्थः यस्मिन् काले विधवा पुनर्विवाहः निषिद्धः इति लोके प्रवृत्तिरासीत् तस्मिन् काले अयं श्लोकः विधवा कस्याश्चित् विधवायाः पुनर्विवाहः कर्तुं कश्चित् कश्चन प्रवृत्तिर्जा काचित् प्रवृत्तिर्जाता तत्र महान् कोलाहलः कृतः विधवा पुनर्विवाहः कार्यो वा न कार्यो महती चर्चा अन्ततः विवाहः कृतः यदि चर्चां कृत्वा अन्ततोऽपि पूर्वं निश्चितमेव यदि कुर्वन्ति तर्हि चर्चायाः प्रयोजनं किम् अन्ते रण्डा विवाहश्चेत् आदावेव कुतो केषाञ्चित् तथा भवति खलु आर्ग्युमेण्ट् कुर्वन्ति किमर्थं मम पक्षः साधीयाम् इति वक्तुं सत्यपक्षः कः इति तादृशप्रसङ्गे यत्र अस्माकं यत्र अस्माकं चर्चा वयं यत्र चर्चां कुर्मः अस्माकं सिद्धान्तान् उपस्थापयामः तत्र किमपि ते अन्ये ये सन्ति ते श्रोतारः सन्ति चेत् ते किमपि अङ्गीकुर्वन्ति चेत् तत्रैव अस्माकं विचाराः प्रस्तोतव्याः यत्र पूर्वाग्रहपीडिताः भवन्ति स्वकीयमेव साधु इति पूर्वमेव निश्चितं भवति येषां तेषां विषये अस्माभिः कोऽपि वादः न कर्तव्यः परित्यक्तव्यः इति अभिप्राये अयं ज्ञानम् अन्ते रण्डा विवाहश्चेत् नादावित् निरस्तपादपे देशे एरण्डोऽपि द्रुमाय एरण्डः इति लघुसस्यं निरस्तपादपे देशे पादपाः नाम वृक्षाः निरस्ताः पादपाः यस्मिन् सः निरस्तपादपः यस्मिन् देशे पादपाः वृक्षाः महावृक्षाः न भवन्ति तत्र एरण्डः अपि लघु सस्यमपि निर्मायते महान् वृक्षः इति हरुगिडा इति एरण्डः अपि निर्मायते महान् वृक्षः इति आचरति कुत्रचित् तथा भवति सभायां पश्यामः यदि कोऽपि ज्ञाता नास्ति पण्डितः नास्ति इति चेत् अहमेव सर्वज्ञः इति भाषणं न एतदेव समीचीनं शास्त्रे तथा अस्ति एव तथा अतः तादृशप्रसङ्गे निरस्तपादपे देशे तस्मिन् प्रसङ्गे मया एकं चिन्तनं यूरोपीय कथनमेव अस्ति।